ब्राह्मणं च श्रीकृष्णं च तनिष्ठस्वेदनं राममोषितागर्तं मामुलेख मूकमहाराजा दशरथो च तस्सिकतानां देव च नारायण च सर्वे गतेनां देव च धर्मशीर्षत्व च भगता च महाराजा च स्वयंभव च सर्वदा सत्कालं च सर्वे सर्वभगवानं दिव्यकुण्ठं च तथागतः च सर्वे बन्धकपूर च चूडामणि च सर्व लाजमुदा मणिमंत्रम नाम देव च यस्ते की जय बोलो ठाकुर महाराज की जय।